सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। गङ्गातीरे मार्कण्डेयः नाम कश्चन मुनिः वसति स्म। तस्य गुरुकुले बहवः शिष्याः आसन्। वासुदेवः तस्य प्रियशिष्यः। तस्य 12 वर्षात्मकम् अध्ययनं यदा समाप्तं तदा गुरुः तम् आहूय अवदत्, शिष्य, अधुना भवान् सर्वविद्यापारङ्गतः अस्ति। अतः इतः परं स्वग्रामं गन्तुम् अर्हति भवान्। गमनात् पूर्वं भवता द्वारकापुरस्य देवराजस्य गृहं दृष्ट्वा आगन्तव्यम्, किन्तु गृहस्य अन्तः न गन्तव्यम् इति। वासुदेवः तस्मिन् एव दिने द्वारकापुरं प्रति प्रस्थितवान्। दिनत्रयात्मकस्य प्रयाणस्य अनन्तरं तं ग्रामं प्राप्य सः ग्रामद्वारे स्थितान् जनान् अपृच्छत्, देवराजस्य गृहं कुत्र इति। वृथा किमर्थं गम्यते तत्र इति उपेक्षया वदन्तः ते देवराजगृहस्थलं सूचितवन्तः। अग्रे गतः सः कूपात् जलम् उद्धरन्तीं महिलां याचित्वा जलं प्राप्य तत् पिबन् ताम् अपृच्छत्, देवराजगृहं कुत्र? तस्य पापिनः नाम किमर्थं मम पुरतः उच्चारयति भवान् इति वदन्ती सा महिला ततः निरगच्छत् एव। किञ्चिदग्रे गतः वासुदेवः कञ्चित् देवालयम् अपश्यत्। तत्र प्रसादत्वेन भोजनवितरणं प्रचलति स्म। नितरां बुभुक्षितः वासुदेवः जनानां पङ्क्तौ उपाविशत्। भोजनसमये स्वपार्श्वे उपविष्टवन्तं कञ्चित् अपृच्छत् वासुदेवः, देवराजः किं धनिकः इति। तदा सः पार्श्वस्थः, धिक् भवन्तं, भोजनकाले तस्य पापिनः नाम स्मारितम् इति वदन् भोजनं परित्यज्य उत्थितः एव। एतद्दृष्ट्वा परिवेषकाः वासुदेवाय अन्नपायसादिकं न परिविष्टवन्तः एव। अपूर्णोदरः एव सः ततः उत्थितवान्। दूरात् एव देवराजस्य गृहं दृष्ट्वा प्रतिगतः सः दिनद्वयस्य अनन्तरं गुरुकुलं प्राप्तवान्। गुरुः तं पुनः अवदत्, रामनाथपुरं गत्वा रामदेवस्य गृहं ज्ञात्वा आगन्तव्यम् इति। शिष्यः अनन्तरदिने एव रामनाथपुरं प्रस्थितवान्। मध्ये मार्गं तेन सोमपुरं प्राप्तं। तत्र स्वगृहस्य पुरतः उपविष्टां काञ्चित् मातरम् अवदत् सः, अम्बा, किञ्चित् जलं ददातु इति। जलं दत्त्वा माता अपृच्छत्, भवता कुत्र गम्यते इति। रामदेवस्य गृहं प्रति इति अवदत् वासुदेवः। अहो, प्रातस्मरणीयः सः इति उक्त्वा सा माता वासुदेवं सनिर्बन्धम् अन्तः नीत्वा भोजनादिकं दत्त्वा सत्कृतवती। ततः निर्गतः वासुदेवः रामनाथपुरं प्राप्य रामदेवस्य गृहं कुत्र इति कञ्चित् अपृच्छत्। सः अपि वासुदेवं गृहस्य अन्तः निमन्त्र्य भोजनादिकं दत्त्वा सत्कृत्य स्वयम् आगत्य रामदेवगृहं प्रादर्शयत्। दूरात् एव तद्दृष्ट्वा वासुदेवः गुरुकुलं प्रत्यगच्छत्। दिनद्वयस्य अनन्तरं गुरुः, वासुदेव, भवान् इतः स्वगृहं गन्तुम् अर्हति। गमनात् पूर्वं भवता देवराज रामदेवयोः पूर्णः परिचयः प्राप्तव्यः इति। एतम् आदेशं पालयन् वासुदेवः पुनरपि द्वारकापुरं प्राप्य देवराजस्य गृहम् अगच्छत्। वैभवोपेतं गृहं तत्। द्वाररक्षकः तस्य प्रवेशं निषिद्धवान्। बहुधा प्रार्थना यदा कृता तदा सः अन्तः गत्वा देवराजं वासुदेवागमनं निवेदितवान्। कोपेन एव बहिः आगत्य देवराजः, किं धनं याचितुम् आगतं भवता? मया कस्मैचिदपि किमपि न दीयते। मम विश्रान्तिः नाशिता भवता। निर्गम्यतामितः इति तर्जयित्वा तं प्रेषितवान्। ततः वासुदेवः रामनाथपुरं प्राप्य रामदेवस्य गृहम् अगच्छत्। पर्णैः निर्मितं प्राचीनं गृहं तत्। कश्चन युवकः तं सादरं स्वागतीकृत्य पानीयभोजनादिदानेन तं सत्कृत्य विश्रान्त्यर्थं व्यवस्थाम् अकरोत्। विश्रान्तेः अनन्तरं सः, अहं रामदेवस्य पुत्रः इति स्वपरिचयम् उक्त्वा आगमनकारणमपृच्छत्। यदा वासुदेवः रामदेवस्य दर्शनेच्छां प्राकटयत् तदा पुत्रः एकं भावचित्रं प्रदर्श्य, मम पिता 20 वर्षेभ्यः पूर्वम् एव दिवङ्गतः। इदानीं तस्य स्मृतिमात्रम् अस्ति लोके इति विषादेन अवदत्। रामदेवः ग्रामस्य विकासाय देवालय, चिकित्सालय, विद्यालय, ग्रन्थालय, धर्मशालोद्यानादीनि यानि कारितवान्
तत्सर्वम् अपश्यत् वासुदेवः। ग्रामे सर्वे रामदेवं सगौरवं स्मरन्ति स्म। देवराजे जीवति सति अपि कोऽपि तस्मिन् आदरवान् न। रामदेवः तु 20 वर्षेभ्यः पूर्वम् एव दिवङ्गतः चेदपि जनाः प्रतिदिनं तं स्मरन्ति। यः समाजहितं चिन्तयति सः मृतोऽपि जीवति। यः स्वार्थमात्रं चिन्तयति स तु जीवन् अपि मृतः एव इति अवगतवान् वासुदेवः मया रामदेवस्य जीवनम् एव अनुसरणीयम् इति सङ्कल्प्य स्वग्रामम् अगच्छत्।